चतुरः काकः। एकः काकः अस्ति। तदा ग्रीष्मकालः। काकस्य पिपासा जलम् आवश्यकम्। अत्र पश्यति जलं नास्ति, तत्र पश्यति जलं नास्ति, कुत्रापि जलं नास्ति। काकः कष्टेन दूरं गच्छति। तत्र सः एकं घटं पश्यति, किन्तु घटे स्वल्पं जलम् अस्ति। काकः किं करोति? जलं कथं पिबामि इति काकः चिन्तयति। काकः चतुरः। सः शिलाखण्डम् आनयति, घटे स्थापयति, पुनः गच्छति, शिलाखण्डम् आनयति, घटे स्थापयति, पुनः गच्छति, शिलाखण्डम् आनयति, घटे स्थापयति। जलम् उपरि उपरि आगच्छति। काकः जलं पिबति। सः अन्यत्र गच्छति। काकः चतुरः किल।